अस्य श्रीकृष्णसहस्रनामस्तोत्रमहामन्त्रस्य पराशरऋषिः अनुष्टुप्छन्दः श्रीकृष्णः परमात्मा देवता श्रीकृष्णेति बीजम् श्रीवल्लभेति शक्तिः शार्ङ्गीति कीलकम् श्रीकृष्णप्रीत्यर्थे जपे विनियोगः ध्यानम् केषाञ्चित् प्रेमपुंसाम् विगलितमनसाम् बाललीलाविलासम् केषाम् गोपाललीलाङ्कितरसिकतनुर्वेणुवाद्येन देवम् केषाम् वामासमाजे जनितमनसि जो दैत्यदर्पापहैवम् ज्ञात्वा भिन्नाभिलाषम् सदयति जगतामीश्वरस्तादृशोऽभूत् श्रीराब्दौ कृतसंस्तवः सुरगणैर्ब्रह्मादिभिः पण्डितैः प्रोद्भूतो वसुदेवसद्मनि मुदा च क्रीडयो गोकुले कंसध्वं सकृते जगाम मधुराम् साराम सद्वारकाम् गोपालोऽखिल गोपिका जनसकः पायादपायात्सनः फुल्लेन्दीवरकान्तिमिन्दुवदनम् बर्हावतम् सप्रियम् श्रीवत्साङ्गमुदारकौस्तुभदरम् पीलाम्बरम् सुन्दरम् गोपीनाम् नयनोत्पलार्चिततनुम् गोगोपसङ्घावृतम् गोविन्दम् कलवेणुवादनरतम् दिव्याङ्गभूषम् भजे ओ कृष्णः श्रीवल्लभः शार्ङ्गी विश्वक्सेन स्वसिद्धितः क्षीरोदधामा व्यूहेशः शेषशायी जगन्मयः भक्तिगम्यस्त्रयी मूर्तिर्भारार्तवसुधास्तुतः देवदेवोदया सिन्धुर्देवदेवशिखामणिः सुखभावः सुखाधारो मुकुन्दो मुदिताशयः अविक्रियक्रियामूर्तिरध्यात्मस्वस्वरूपवान् शिष्टाभिलक्ष्यो भूतात्मा धर्मत्राणार्थचेष्टितः अन्तर्यामी कलारूपः कालावयवसाक्षिकः वसुधायासकर्णो नारदप्रेरणोन्मुखः प्रभूष्णुर्नारदोद्गीतो लोकरक्षापरायणः रौविनेयकृतानन्दो योगज्ञाननियोजकः महागुहान्तर्निक्षिप्तः पुराणवपुरात्मवान् शूरवंशैकधीः शौरिः कंसशङ्काविषादकृत् वसुदेवोल्लसच्छक्तिर्देवक्यष्टमगर्भगः वसुदेवसुतः श्रीमान् देवकीनन्दनो हरिः आश्चर्यबालः श्रीवत्सलक्ष्मवक्षाश्चतुर्भुजः स्वभावोत्कृष्टसद्भावः कृष्णाष्टम्यन्तसम्भवः राजापत्यर्क्षसम्भूतो निशीथसमयोदितः शङ्खचक्रगदा पद्मपाणिः पद्मनिभेक्षणः किरीटीकौस्तुभोरस्कस्फुरन्मकरकुण्डलः वीतवासाघनश्यामः कुञ्जिताञ्चितकुन्तलः सुव्यक्तव्यक्ताभरणः सूतिकागृहभूषणः कारागारान्धकारघ्नः पितृप्राग्जन्मसूचकः वसुदेवस्तुतस्तोत्रम् तापत्रयनिवारणः निरवद्यक्रियामूर्तिर्न्यायवाक्यनियोजकः अदृष्टचेष्टकूटस्थो धृतलौकिकविग्रहः महर्षिमानसोल्लासो महीमङ्गलदायकः सन्तोषितसुरव्रातः साधुचित्तप्रसादकः
जनकोपाय निर्देष्टा देवकी नयनोत्सवः पितृपाणि परिष्कारो मोहितागार रक्षकः स्वशक्त्युद्घाटिता शेषकपाटः पितृवाहकः शेषो रगपनाच्छत्रः शेषोक्ताख्या सहस्रकः यमुनापूरविध्वंसी स्वभासोद्भासितव्रजः कृतात्मविद्याविन्यासो योगमायाग्रसम्भवः दुर्गानिवेदितोद्भावो यशोदाकल्पशायकः नन्दगोपोत्सवस्फूर्तिर्व्रजानन्दकरोदयः सुजातजातकर्मश्रीर्गोपीभद्रोक्तिनिर्वृतः अलीकनिद्रोपगमः पूतनास्तनपीडनः स्तन्यात्तपूतना प्राणपूतनाक्रोशकारकः विन्यस्तरक्षा गोधूलिर्यशोदाकरलालितः नन्दाग्रातशिरो मध्यः पूतनासुगतिःप्रदः बालपर्यङ्गनिद्रालुर्मुखार्पितपदाङ्गुलिः अञ्जनस्निग्धनयनः पर्यायाङ्कुरितस्मितः लीलाक्षस्तरलालोकः शकटासुरभञ्जनः द्विजोदितस्वस्त्यजनो मन्त्रभूतजलाप्लुतः यशोदोत्सङ्गपर्यङ्गो यशोदामुखवीक्षकः यशोदास्तन्यमुदितस्तृणावर्तादिदुःसहः तृणावर्तासुरध्वंसी मातृविस्मयकारकः प्रशस्तनामकरणो जानुचङ्क्रमणोत्सुकः व्यालम्बीचूलिकारत्नो घोषगोपप्रकर्षणः स्वमुखप्रतिबिम्बार्थी ग्रीवाव्याघ्रनखोज्ज्वलः पङ्कानुलेपरुचिरो मांसलोरुकटीतटः घृष्टजानुकरद्वन्द्वः प्रतिबिम्बानुकारकृत् अव्यक्तवर्णवाग्वृत्तिस्मितलक्ष्यरतोद्गमः धात्रीकरसमालम्बी प्रस्खलच्चित्रचङ्क्रमः अनुरूपवयस्याढ्यश्चारुकौमारचापलः वत्सपुच्छसमाकृष्टो वत्सपुच्छविकर्षणः विस्मारितान्यव्यापारो गोपगोपीमुदावहः अकालवत्सनिर्मोक्ता व्रजव्याक्रोशसुस्मितः नवनीतमहाचोरोदारकाहारदायकः पीडोलोकलसोपानः क्षीरभाण्डविभेदनः शिक्यभाण्डसमाकर्षिध्वान्ताकारप्रवेशकृत् भूषारत्नप्रकाशाढ्यो गोप्युपालम्भवत्सितः परागधूसराकारो मृद्भक्षणकृते क्षणः बालोक्तमृत्कथारम्भो मित्रान्तर्गूढविग्रहः कृतसन्त्रासलोलाक्षो जननी प्रत्ययावहः मातृदृश्यात्तवदनो वक्ररक्षचराचरः यशोदालालितस्वात्मा स्वयं स्वाच्छन्द्यमोहनः सवित्री स्नेहसंश्लिष्टः सवित्री स्तनलोलुपः नवनीतार्थनाप्रह्वोदमनीतमहाशनः मृषाकोपप्रकम्पोष्ठो गोष्ठाङ्गणविलोकनः दधिमन्थघटीभेत्ता किङ्किनीक्वाणसूचितः हय्यङ्गवीनरसिको मृषाश्रुश्चौर्यशङ्कितः जननीश्रमविज्ञाता दामबन्धनियन्त्रितः रामाकल्पश्च लापाङ्गो गाढो लूखलबन्धनः आकृष्टो लूखलोऽनन्तः कुबेरसुतशापवित् नारदोक्तिपरामर्षि यमलार्जुनभञ्जनः धनरात्मजसङ्गुष्टो नन्दनोचितबन्धनः बालकोद्गीतनिरतो बाहुक्षेपोदितप्रियः आत्मज्ञमित्रवशगो गोपीगीतगुणोदयः प्रस्थानशकटारूढो वृन्दावनकृतालयः गोवत्सपालनैकाग्रो नानाक्रीडापरिच्छदः क्षेपणीक्षेपणप्रीतो वेणुवाद्यविशारदः वृषवत्सानुकरणो वृषध्वानविडम्बनः नियुद्धलीलासंहृष्टः पूजानुकृतकोकिलः उपात्तहंसगमनः सर्वजन्तुरुतानुकृत् भृङ्गानुकारी दध्यन्न चोरो वत्सपुरःसरः बलीभगासुरग्राही भगतालुप्रदाहकः भीतगोपार्पकाहूतो भगचञ्चुविदारणः बकासुरारिर्गोपालो बालो बालाद्भुतावहः
బలభద్రసమాశ్రేక్షః కృతక్రీడానిలాయనః క్రీడాసేతునిధానయ్ఞప్లవంగోత్ప్లవనోద్భుతః కందుకక్రీడనో లుప్తనందాదిభవవేదనః సుమనోలంకృతశిరాస్వాదుస్నిగ్ధాన్నశక్యభృత్ గుంజాప్రాళంబనఛన్నః పింఛైరళకవేషకృత్ మన్యాశనప్రియశృంగరవాకారితవత్సకః మనోజ్ఞపల్లవోత్తంసపుష్పస్వేచ్ఛాత్తషట్పదః మంజుషింజితమంజీరచరణకరకంగణః అన్యోన్యశాసనక్రీడాపటుః పరమకైతవః ప్రతిధ్వానప్రముదితశాఖాచతురచంక్రమః అగదానవసంహర్తా వ్రజవిఘ్నవినాశనః వ్రజసంజీవనశ్రేయో నిధిదానవముక్తిదః కాళిందీపులినాశీనః సహ భుక్తవ్రజార్భకః కక్షాజఠరవిన్యస్తవేణువల్లవచేష్టితః భుజసంధ్యంతరన్యస్తశృంగవేత్రశుచిస్మితః వామపానిస్తదధ్యన్నకపలకలభాషనః అంగుల్యంతరవిన్యస్తఫలః పరమపావనః అదృశ్యతన్నక్వాన్వేషీవల్లభాద్గహభీతిః అదృష్టవత్సవవ్రాతో బ్రహ్మవిజ్ఞాతవైభవః గోవత్సవత్సవాన్వేషీ విరాట్పురుషవిగ్రహః స్వసంకల్పానురూపార్థో వత్సవత్సవరూపదృక్ యథావత్సక్రియారూపో యథాస్థాననివేశనః తథా వ్రజార్భకాకారో గోపోపీస్తన్యపస్సుఖీ చిరాద్వలోహితో దాంతో బ్రహ్మవిజ్ఞాతవైభవః విచిత్రశక్తిర్వ్యాళీనసృష్టగోవత్సవత్సపః బ్రహ్మకృపాకరో ధాతృస్తుతః సర్వార్థసాధకః బ్రహ్మ బ్రహ్మమయో వ్యక్తస్తేజో రూపస్వరాత్మకః నిరుక్తం వ్యాకృతిర్వ్యక్తో నిరాలంబనభావనః ప్రభవిష్ణురతంత్రీకో దేవపక్షార్థరూపదృక్ అకామః సర్వవేదాధిరణీయస్థూలరూపవాన్ వ్యాపీ వ్యాప్య కృపాకర్తా విచిత్రాచారసమ్మతః ఛందోమయః ప్రధానాత్మా మూర్తా మూర్తిద్వయాకృతి అనేకమూర్తిరక్రోధః పరః ప్రకృతిరక్రమః సకలావరణోపేతః సర్వదేవో మహేశ్వరః మహాప్రభావనః పూర్వవత్సవత్సపదర్శకః కృష్ణయాదవ గోపాలో గోపాలోకనహర్షితః స్మితేక్షాహర్షిత బ్రహ్మా భక్తవత్సలవాక్ప్రియః బ్రహ్మానందాశ్రుతౌతాంఘ్రిర్లీలావైచిత్ర్యకోవిదః బలభద్రైకహృదయో నామాకారితగోకులః గోపాలబాలకో భవ్యో రజ్జుయజ్ఞోపవీతవాన్ వృక్షచ్ఛాయాకతాశాంతిర్గోపోత్సంగోపహర్హణః గోపసంవాహితపదో గోపవ్యజనవీజితః గోపగానసుఖోన్నిద్రశ్రీదామార్జితసౌహృదః సునందసుకృదేకాత్మా సుబలప్రాణరంజనః కాళీవనకృతక్రీడో బలపాదితధేనుకః గోపీ సౌభాగ్య సంభావ్యో గోధూలిచ్చులితాలకః గోపీ విరహసంతప్తో గోపికాకృతమజ్జనః ప్రళంబబాహురుత్పుల్లపుండరీకావతంసకః విలాసలలితస్మేరగర్భలీలావలోకనః స్రఘోషానులేపాఢ్యో జనన్యుపహృతాన్నభుక్ వరశయ్యాశయో రాధా ప్రేమసల్లాపనిర్వృతః యమునాతటసంచారీ విషార్తవ్రజహర్షతః కాళియక్రోధజనకవృద్ధాహిపులవేష్టితః కాళియాహిపనారంగనటః కాళియమర్దనః నాగపత్నీస్తుతిప్రీతో నానావేషసమృద్ధికృత్ అవిశ్వక్లదృగాత్మేశ స్వదృగాత్మస్తుతిప్రియః సర్వేశ్వరః సర్వగుణప్రసిద్ధః సర్వసాత్వతః అకుంఠధామా చంద్రార్కదృష్టిరాకాశనిర్మలః అనిర్దేశ్యగతిర్నాగవనితాపతివైక్షతః స్వాంఘ్రిముద్రాంగనాగేంద్రమూర్ధాకాళీయసంస్తుతః అభయో విశ్వతశ్చక్షుస్తుతోత్తమగుణః ప్రభుః అహమాత్మా మరుత్ప్రాణః పరమాత్మా ద్విజీషవాన్ నాగోపాయనహృష్టాత్మా హృదోత్సారితకాళీయః బలభద్రసుకాలాపో గోపాలింగణనిర్వృతః దావాగ్నిహితగోపాలగోప్తా దావాగ్నినాశనః నయనాచ్ఛాదనక్రీడాలంబటో నృపచేష్టితః
काकपक्षधरः सौम्यो बलवाहककेलिमान् बलगादितदुर्धर्षप्रलम्बो बलवत्सलः मुञ्जाटव्यग्निशमनप्रावृट्कालविनोदवान् शिलान्यस्तान्नभृद्दैत्यसंहर्ताशाद्वलासनः सदाप्तगोपिकोद्गीतः कर्णिकारावतंसकः नटवेषधरः पद्ममालाङ्गो गोपिकावृतः गोपीमनोहरापाङ्गो वेणुवादनतत्परः विन्यस्तवदनाम्बोजश्चारुशब्दकृतादनः बिम्बाधरार्पितोदारवेणुर्विश्वविमोहनः व्रजसंवर्णितश्राव्यवेणुनादश्रुतिप्रियः गोगोपगोपी जन्मेत्सुर्ब्रह्मेन्द्राद्यभिवन्दितः गीतश्रुतिसरित्पूरो नादनर्तितपर्हिणः रागपल्लविस्थानुर्गीतानमितपादपः विस्मारितत्र नग्रासमृगो मृगविलोभितः व्याघ्रादिहिंस्रसगजवैरहर्तासुगायनः गाढोदीरितगोवृन्दप्रेमोत्कर्णिततर्णकः निष्पन्दयानब्रह्मादिवीक्षतो विश्ववन्दितः शाखोत्कर्णशकुन्दौघश्चत्रायितबलाहकः प्रसन्नः परमानन्दश्चित्रायितचराचरः गोपिकामदनो गोपीकुचकुङ्कुममुद्रितः गोपिकन्याजलक्रीडाहृष्टो गोप्यं शुकापहृत् स्कन्धारोपितगोपस्त्रीवासाः कुन्दनिभस्मितः गोपीनेत्रोत्पलशशी गोपिकायाचितांशुकः गोपी नमस्क्रियादेष्टा गोप्येककरवन्दितः गोप्यञ्जलिविशेषार्थी गोपक्रीडाविलोभितः शान्तवासस्फुरद्गोपी कृताञ्जलिरघापहः गोपीकेलिविलासार्थी गोपी सम्पूर्णकामदः गोपस्त्रीवस्त्रदो गोपी चित्तचोरः कुतूहली वृन्दावनप्रियो गोपबन्धुर्यज्वान्नयाचितः यज्ञेशो यज्ञभावज्ञो यज्ञपत्न्यभिवाञ्छितः मुनिपत्नीवितीर्णान्न तृप्तो मुनिवधूप्रियः द्विजपत्न्यभिभावज्ञो द्विजपत्नीवरप्रदः प्रतिरुद्धसती मोक्षप्रदो द्विजविमोहितः मुनिज्ञानप्रदो यज्वस्तुतो वासवयागवित् पितृप्रोक्तक्रियारूपशक्रयागनिवारणः शक्रामरशकरः शक्रवृष्टिप्रशमनोन्मुखः गोवर्धनधरो गोपगोवृन्दत्राणतत्परः गोवर्धनगिरिच्छत्रचण्डदण्डभुजार्गलः सप्ताहविधृतान्तीन्द्रो मेघवाहनगर्वः ज्वरागुरोपरिविन्यस्तक्ष्माधरक्ष्मावृदच्युतः स्वस्थानस्थापितगिरिर्गोवीरध्यक्षतार्चितः सुमनः सुमनो वृष्टिवृष्टो वासववन्दितः कामधेनुपयः पूराभिषिक्तः सुरभिस्तुतः धराङ्ग्रेयोषधीरोमा धर्मगोप्ता मनोमयः ज्ञानयज्ञप्रियः शास्त्रनेत्र सर्वार्थसारथिः ऐरावतकरानीतव्ययद्गङ्गाप्लुतो विभुः ब्रह्माभिषिक्तो गोगोप्ता सर्वलोकशुभङ्करः सर्ववेदमयो मग्ननन्दान्वेषपितृप्रियः वरुणोदीरितात्मेक्षा कौतुको वरुणार्चितः वरुणानीतजनको गोपज्ञातात्मवैभवः स्वर्लोकालोकसंहृष्टगोपवर्गात्रिवर्गतः ब्रह्महृद्गोपितो गोपदृष्टा ब्रह्मपदप्रदः शरच्चन्द्रविकारोत्कश्रीपतिर्वशगोक्षमः भयावहो भर्तृरुद्धगोपिकाध्यानगोचरः गोपिकानयनास्वाद्यो गोपीनर्मोक्तिनिर्वृतः गोपिकामानहरणो गोपिकाशतयूथपः वैजयन्ती स्वकल्पो गोपिकामानवर्धनः गोपकान्तासु निर्देष्टा कान्तो मन्मथमन्मथः स्वात्मास्य दत्तताम्बूलः फलितोत्कृष्टयौवनः वल्लवीस्तनसक्ताक्षो वल्लवी प्रेमचालितः गोपीचेलाञ्चलासीनो गोपीनेत्राब्जषट्पदः रासक्रीडासमासक्तो गोपीमण्डलमण्डनः गोपीहेममणिश्रेणिमध्येन्द्रमणिरुज्ज्वलः विद्याधरेन्दुशापघ्नः शङ्खचूडशिरोहरः शङ्खचूडशिरोरत्नसम्प्रेणितबलोनगः
अरिष्टारिष्टकृद्दुष्टकेशिदैत्यनिषूदनः सरसस्स्मितमुखः सुस्थिरो विरहाकुलः सङ्कर्षणार्पितप्रीतिरक्रूरध्यानगोचरः अक्रूरसंस्तुतो गूढो गुणवृत्त्युपलक्षितः प्रमाणगम्यस्तन्मात्रावयवी बुद्धितत्परः सर्वप्रमाणप्रमधी सर्वप्रत्ययसाधकः पुरुषश्च प्रधानात्मा विपर्यासविलोचनः मधुराजनसंवीक्ष्यो रजगप्रतिघातकः विचित्राम्बरसंवीतो मालाकारवरप्रदः कुब्जावक्रत्वनिर्मोक्ता कुब्जायौवनदायकः कुब्जाङ्गरागसुरभिः कंसकोदण्डखण्डनः धीरः कुवलयापीडमर्दनः कंसभीतिकृत् दन्तिदन्तायुधो रङ्गत्रासको मल्लयुद्धवित् चानूरहन्ता कंसालिर्देवकी हर्षदायकः वसुदेवपदानम्रः पितृबन्धविमोचनः उर्वीभयापहो भूप उग्रसेनाधिपत्यतः आज्ञास्थितशचीनाथः सुधर्मानयनक्षमः आद्यो द्विजादिसत्कर्ता शिष्टाचारप्रदर्शकः सान्दीपनिकृताभ्यस्तविद्याभ्यासैकधीसुधी गुर्वभीष्टक्रियादक्षः पश्चिमोदधिपूजितः अथ पञ्चजनप्राप्तपाञ्चजन्योऽयमार्चितः धर्मराजजयानीतगुरुपुत्र उरुक्रमः गुरुपुत्रप्रदर्शास्ता मधुराजसभासदः जामदग्न्यसमभ्यर्च्यो गोमन्दगिरिसञ्चरः गोमन्तगावशमनो गरुडानीतभूषणः चक्राद्यायुधसंशोभी जरासन्धमदापहः शृगालावनिवालघ्नशृगालात्मजराज्यतः विध्वस्तकालयवनो मुचुकुन्दवरप्रदः आज्ञापितमहाम्भोधिर्द्वारकापुरकल्पनः द्वारकानिलयो रुक्मीमानहन्ताय दूद्वाः रुचिरो रुक्मिणी जानिः प्रद्युम्न जनकः प्रभुः अपाकृतत्रिलोकार्तिरनिरुद्धपितामहः अनिरुद्धपदान्वेषी चक्री गरुडवाहनः बाणासुरपुरेरोद्धा रक्षाज्ज्वलनयन्त्रचित् धूतप्रमथसंरम्भो जितमाहेश्वरज्वरः षट्चक्रशक्तिनिर्जेता भूतवेतालमोहकृत् शम्भुत्रिशौलचिच्छम्भुजम्भनः शम्भुसंस्कृतः इन्द्रियात्मेन्दुहृदयः सर्वयोगेश्वरेश्वरः हिरण्यगर्भहृदयो मोहावर्तनिवर्तनः आत्मज्ञाननिधिर्मेधाकोशस्तन्मात्ररूपवान् इन्द्रोऽग्निवदनः कालनाभः सर्वागमाध्वकः तुरीयसर्वी साक्षी द्वन्द्वारामात्मदूरकः अज्ञातपारो वश्य श्रीरव्याकृतविहारवान् आत्मप्रदीपो विज्ञानमात्रात्मा श्रीनिकेतनः बाणबाहुवनच्छेत्रा महेन्द्रप्रीतिवर्धनः अनिरुद्धनिरोधज्ञो जलेशाकृतगोकुलः जलेशविजयी वीरः सत्राजिद्रत्नयाचकः ऋषेहान्वेषणोद्युक्तो जाम्बवद्धृतरत्नतः जितर्क्षराजतनया हर्ता जाम्बवती प्रियः सत्यभामा प्रियः कामः शतधन्वशिरोरहः कालिन्दीपतिरक्रूरबन्धुरक्रूररत्नदः कैकेयीरमणो भद्रा हर्ता नाग्निजितीधवः माद्रीमनोहरः शैव्या प्राणबन्धुरुरुक्रमः सुशीलादयितो मित्रविन्दा नेत्रमहोत्सवः लक्ष्मणावल्लभो रुद्रप्राज्योतिषमहापुरः सुरपाशावृतिच्छेदी मुरारिक्रूरयुद्धवित् हयग्रीवशिरोहर्ता सर्वात्मा सर्वदर्शनः नरकासुरविच्छेत्ता नरकात्मजराज्यतः पृथ्वीस्तुतः प्रकाशात्मा हृद्यो यज्ञफलप्रदः गुणग्राही गुणद्रष्टा गूढस्वात्मा विभूतिमान् कविर्जगदुपद्रष्टा परमाक्षरविग्रह प्रपन्नपालनो माली महद्ब्रह्मविवर्धनः वाच्यवाचकशक्त्यर्थः सर्वव्याकृतसिद्धितः स्वयम् प्रभुरनिर्वेद्य स्वप्रकाशश्चिरन्तनः नादात्मा मन्त्रकोटीशो नानावादनिरोधकः
गन्धर्वकोटिलावण्यः परार्थैकप्रयोजकः अमरीकृतदैवोघः कन्यकाबन्धमोचनः षोडशस्त्रीसः श्रेषः कान्तः कान्तामनोभवः क्रीडारत्नाचलाहर्ता वरुणश्छत्रशोभितः शक्राभिवन्दितः शक्रजननी कुण्डलप्रदः अदितिप्रस्तुतस्तोत्रो ब्राह्मणो दुष्टचेष्टनः पुराणसंयमे जन्मा लिप्तः षड्विंशकोऽर्थदः यशस्य नीतिराद्यन्तरहितः सत्कथाप्रियः ब्रह्मबोधः परानन्दः पारिजातापहारकः पौण्ड्रकप्राणहरणः काशीराजनिषूदनः कृत्यागर्वप्रशमनो विचक्रवदीक्षितः हंसविध्वंसनः साम्बजनकोडिम्बकार्दनः मुनिर्गोप्ता पितृवरप्रदः सवनदीक्षितः रथीसारथ्य निर्देष्टा फाल्गुनः फाल्गुनप्रियः सप्ताब्धिस्तम्भनोद्भातो हरिः सप्ताब्धिभेदनः आत्मप्रकाशः पूर्णः श्रीरादिनारायणेक्षितः विप्रपुत्रप्रदश्चैव सर्वमातृसुतप्रदः आर्थविस्मयकृत्पार्थप्रणवार्थप्रबोधनः कैलासयात्रा सुमुखो बदर्याश्रमभूषणः घण्टाकर्णक्रियामौढ्यात्तोषितो भक्तवत्सलः मुनिवृन्दादिविध्येयो घण्टाकर्णवरप्रदः तपश्चर्यापरश्चीरवासाः लिङ्गजडाधरः प्रत्यक्षीकृतभूतेशः शिवस्तोता शिवस्तुतः कृष्णा स्वयंवरालोककौतुकी सर्वसम्मतः बलसंरम्भशमनो बलदर्शितपाण्डवः यतिवेशार्जुनाभीष्टदायी सर्वात्मगोचरः सुभद्रापाल्गुनोद्वाहकर्ता प्रीणितपाल्गुनः खाण्डवप्रीणिताक्ष्युष्मान्मयदानवमोचनः सुलभो राजसूयार्घिरणियोजकः भीमादिदो मागधात्मजराज्यतः राजबन्धननिर्मोक्ता राजसूयाग्रपूजनः चैत्याद्य सह नो भीष्म स्तुतः सात्मदपूर्वजः सर्वात्मार्थसमाहर्ता मन्दराचलधारकः यज्ञावतारः प्रह्लादप्रतिज्ञाप्रतिपालकः बलियज्ञसभाध्वंसी दृप्तक्षत्रकुलान्तकः दशग्रीवान्तगोजेतारेवती प्रेमवल्लभः सर्वावताराधिष्ठाता वेदवाक्यविमोहनः कलिदोषनिराकर्ता दशनामादृढव्रतः अमेयात्मा जगत्स्वामी वाग्मी चैत्यशिरोहरः द्रौपदीरचितस्तोत्रः केशवः पुरुषोत्तमः नारायणो मधुपतिर्माधवो दोषवर्जितः गोविन्दः पुण्डरीकाक्षो विष्णुश्च मधुसूदनः त्रिविक्रमस्त्रिलोकेशो वामनः श्रीधरः पुमान् ऋषिकेशो वासुदेवः पद्मनाभो महाकृतः दामोदरश्चतुर्व्यूहः पाञ्जालिमानरक्षणः साल्वघ्नः समरश्लाघी दन्तवक्रनिबर्हणः दामोदरप्रियसखा पितृकास्वादनप्रियः घृणी दामोदरः श्रीदो गोपी पुनरवेक्षकः गोपिकामुक्तितो योगी दुर्वासस्तृप्तिकारकः अभिज्ञातव्रजाकीर्णपाण्डवालोकनोजी पार्थसारथ्यनिरतः प्राज्ञः पाण्डवदूत्यकृत् विदुरादित्यसन्तुष्टः कुन्ती सन्तोषदायकः सुयोधनस्थिरस्कर्ता दुर्योधनविकारवित् विदुराभिष्टुतो नित्यो वाष्णेयो मङ्गलात्मकः पञ्चविंशतितत्त्वेशश्चतुर्विंशतिदेहभाक् सर्वानुग्राहकः सर्वदाशार्कः सततार्चितः अचिन्त्यो मधुरालापः साधुदर्शी दुरासदः मनुष्यधर्मानुगतः कौरवेन्द्रक्षयेक्षितः उपेन्द्रोदानवारादिरुरुगीतो महाद्युतिः ब्रह्मण्यदेव श्रुतिमान् गोब्राह्मणगिताशयः वरशीलशिवारम्भ सुविज्ञानविमूर्तिमान् स्वभावशुद्ध सन्मित्र सुशरण्यः सुलक्षणः प्रतोदबृद्विश्वरूप विस्मारित धनञ्जयः सामगानप्रियो धर्मधेनुर्वर्णोत्तमो व्ययः चतुर्युगक्रियाकर्ता विश्वरूप प्रदर्शकः ब्रह्मबोधपरित्रादपार्थो भीष्मार्थचक्रभृत्
अर्जुनायास विद्वंसे कालतम् श्राविभूषणः सुजातानन्दमहिमा स्वप्नव्यापारितार्जुनः अकालसन्ध्याघटनश्चक्रान्तरितभास्करः दुष्टप्रमथनः पार्थ प्रतिज्ञापरिपालकः सिन्धुराजशिरः पातस्थानभक्ता विवेकदृक् सुभद्राशोकहरणो द्रोणोत्सेकादिविस्मितः पार्थमन्युनिराकर्ता पाण्डवोत्सवदायकः अङ्गुष्ठाक्रान्तकौन्तेयरथः शक्तो हि शीर्षचित् कालकोपप्रशमनो भीमसेन जयप्रदः अश्वत्थामफलायासत्रातपाण्डुसुतः कृती इशीकास्रप्रशमनो द्रौणरक्षाविचक्षणः पार्थापहारितद्रौणी चूडामणिरभङ्गुरः धृतराष्ट्रपरामृष्टभीमप्रतिकृतिस्मयः भीष्मबुद्धिप्रदशान्तः शरच्चन्द्रनिभाननः गदाग्रजन्मा पाञ्जाली प्रतिज्ञापरिपालकः गान्धारीकोपधृग्गुप्तधर्मसूनुरनामयः प्रपन्नात्तिभयच्छेत्ता भीष्मशल्यव्यधावहः शान्तः शान्तनवोदीर्णः सर्वधर्मसमाहितः स्मारितब्रह्म विद्यार्थप्रीतपार्थो महाश्रवित् प्रसादपरमोदारो गाङ्गेयसुगतिप्रदः द्विपक्षपक्षक्षयकृत्परीक्षित्प्राणरक्षणः जगद्गुरुर्धर्मसूनोर्वाजिमेधप्रवर्तकः विविधार्थाप्तसत्कारो मासकात्परिवर्तदः उत्तङ्गहर्षदात्मीयदिव्यरूपप्रदर्शकः जनकावगतस्वोक्तभारतः सर्वभावनः असोढयादवोद्रेको विहिताप्तादिपूजनः समुद्रस्थापिताश्चर्यमुसलो वृष्णिवाहकः मुनिशापायुधः पद्मासनादित्रिदशार्चितः वृष्टिप्रत्यवहारोत्कस्वधागमनोत्सुकः प्रभासावगमोद्युक्तो नानाविधनिमित्तकृत् सर्वयादवसंसेव्यः सर्वोत्कृष्टपरिच्छदः वेलाकणानसञ्चारी वेलानिलहृदश्रमः कालात्मायादवोऽनन्तस्तुतिसन्तुष्टमानसः द्विजालोकनसन्तुष्टः पुण्यतीर्थमहोत्सवः सत्काराख्यादिताशेषभूसुरसुरवल्लभः पुण्यतीर्थाभृतः पुण्यः पुण्यदस्तीर्थपावनः विप्रसात्कृतभोकोटिशतकोटिसुवर्णदः सुमायामोहिताशेषवृष्णिवीरो विशेषवित् जलजायुधनिर्देष्टो स्वात्मा वेशितयादवः देवताभीष्टवरदः कृतकृत्यः प्रसन्नभीः स्थिरशेषायुधबलः सहस्रपनिरीक्षणः ब्रह्मवृक्षवरच्छायासीनः पद्मासनस्थितः प्रत्यगात्मा स्वभावार्थः प्रणिधानपरायणः व्याधेषु विद्धपूज्याङ्घ्रिर्निषादभयमोचनः पुलिन्दस्तुतिसन्तुष्टः पुलिन्दसुगतिप्रदः दारुकार्पितपार्थादिकरणीयोक्तिरीषितः दिव्यदुन्दुभिसंयुक्तः पुष्पवृष्टिः प्रपूजितः पुराणः परमेशानः पूर्णभूमा परिष्टुतः पतिराद्यः परम् ब्रह्म परमात्मा परात्परः श्रीपरमात्मा परात्पर ओम् नम इति इदम् सहस्रम् कृष्णस्य नाम्नाम् सर्वार्थदायकम् अनन्तरूपी भगवान् व्याख्यातादौ स्वयम्भुवे तेन प्रोक्तम् वसिष्ठाय ततो लब्ध्वा पराशरः व्यासाय तेन सम्प्रोक्तम् शुको व्यासादवाप्तवान् तच्छिष्येर्बहुभिर्भूमौ ख्यापितम् द्वापरे युगे कृष्णाज्ञया हरिहरः कलौ प्रख्यापयद्विभुः इदम् पठति भक्त्या यः शृणोति स समाहितः स्वसिद्ध्यै प्रार्थयन्त्येनम् तीर्थक्षेत्रादिदेवताः प्रायश्चित्तान्यशेषाणि नालम्यानि व्यवोहितुम् तानि पापानि नश्यन्ति सकृतस्य प्रशंसनात् ऋणत्रयविमुक्तस्य श्रौतस्मार्तानुवर्तिनः ऋषेस्त्रिमूर्तिरूपस्य फलम् विन्देदिदम् पठन् इदम् नाम सहस्रम् यः पठत्येतच्छृणोति च शिवलिङ्गसहस्रस्य सप्रतिष्ठाफलम् लभेत् इदम् किरीटी सञ्जप्य जयी पाशुपतास्त्रभाग् कृष्णस्य प्राणभूतः सन् कृष्णम् सारथिमाप्तवान् द्रौपद्यादमयन्त्या च सावित्र्या च शीलया दुरितानि चितान्येतज्जपादाप्तम् च वाञ्छितम्
किमिदं बहुनाशं सन्मानभोमोदनिर्भरः ब्रह्मानन्दमवाप्यान्ते कृष्णसायुज्यमाप्नुयात्। अस्य श्रीकृष्णसहस्रनामस्तोत्रमहामन्त्रस्य पराशरऋषिः अनुष्टुप्छन्दः।